गणानाम् त्वा गणपतिगुं हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् आसत्येन रजसा वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन सविता रथेना देवो याति भुवना विपश्यन् अग्निम् दूतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाम् चतुष्पदामुत च द्विपदाम् निष्क्रीतोऽयम् यज्ञियम् भागमेतुरायस्पोषा यजमानस्य सन्तु अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गथे अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः अग्निर्मूर्धादिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुम् सिजिन्वती स्योना पृथिविभवा नृक्षरा निवेशनी यच्छा नः शर्म सप्रथाः क्षेत्रस्य पतिना वयगुम् हितेनेव जयामसि गामश्वम् पोषयित्वासनो मृडातीदृशे अधिदेवता प्रत्यधिदेवता सहिताय अङ्गारकाय नमः उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुम् सुजेथामयम् च पुनः कृण्वग्स्त्वा पितरम् युवानमन्वातागुम् सेत्पयितन्तु मेतम् इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुम् सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रे स्थो विष्णोः स्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः बृहस्पते अतियधर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्दीदयच्च वसर्त प्रजात तदस्मासु द्रविणन्धेहि चित्रम् इन्द्रमरुत्व इह पाहि सोमं यथा शार्याते अपि बस्सुतस्य तव प्रणीति तव शूरशर्मन्ना विवासन्ति कवयः सुयज्ञाः ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुद्धिया उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विवह अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः
प्रवः शुक्राय भानवे भरद्वम् हव्यम् मतिम् चाग्नये सुपूतम् यो दैव्यानि मानुषा जनो गुंषि अन्तर्विश्वानि विद्मना जिगाति इन्द्राणी मासु नारिषु सुपत्नीमहमश्रवम् न ह्यस्या अपरम् च न जरसा मरते पतिः इन्द्रम् वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः ॐ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः प्रजापतेन त्वदेतान्यन्यो विश्वजातानि परिता बभूव यत्कामास्ते जुगुमस्तन्नो अस्तु वयज्ञस्यामपतयोरयीणाम् यमयमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा कविशस्तावहन्ते न राजन् हविषामादयस्व ॐ अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूती सदा वृद्धः सखा कया सचिष्ठया वृता आयङ्गौः पृश्निरक्रमेदसनन्मातरम् पुनः पितरम् च प्रयान्त्सुवः यत्ते देवे निर्हृतिरामबन्धदामग्रीवास्वविचत्यम् इदम् ते तद्विश्याम्यायुषो न मध्यादथा जीवः पितुमद्धि प्रमुक्तः ॐ अधिदेवता प्रत्यधिदेवता सहिताय राघवे नमः ॐ केतुम् कृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्भिरजायथाः ब्रह्मादेवानाम् पदवीः कवीनामृषिर्विप्राणाम् महिषो मृगाणाम् श्येनो गृध्रा नागस्वधितिर्वना नागुम् सोमः पवित्रमत्येति रेभन्ने सचित्रचित्रम् चितयन्तमस्मे चित्रक्षत्रचित्रतमम् वयोधाम् चन्द्रम् रयिम् पूर्वीरम् बृहन्तम् चन्द्राभिर्गृणते युवस्व ॐ अधिदेवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः।